वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रवथास्य शिष्यं श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तं तोटकं वार्तिककारमन्यान्नस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपार करुणा सिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। मौनौ व्याख्या प्रकटित परब्रह्मतत्त्वं युवानम् मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानां वर्षिष्ठमन्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनम्
दक्षिणामूर्तिमीडे महात्मा राममुदितवदन दक्षिणामूर्तिमीडे दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निषण्णम् वटविटपि समीपे भागे निषण्णम् सकलमुनिजनानां ज्ञानदातारमारात् सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् देवम् जननमरणदुःखच्छेददक्षं नमामि जननमरणदुःखच्छेददक्षं नमामि चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा चित्रं बडतरोन्मूले वृद्धा गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयाः गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयाः निर्भये सर्वविद्यानां भिषजे भवरोगिणाम् निधये सर्वविद्यानां भिषजे भवरोगिणाम् गुरवे सर्वलोकानां दक्षिणामूर्तये नमः गुरवे सर्वलोकानां दक्षिणामूर्तये नमः ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्धूतं यथा निद्रया पश्यन्नात्मनि मायया बहिर्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम्
माया कल्पितदेशकालज्ञानवैचित्र्यं मायावीव विजृम्भयत्यपि महायोगी वयस्वेच्छया मायावीव विजृम्भयत्यपि महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते भासते साक्षात्तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् साक्षात्तमसीति वेदवचसा यो बोधयत्याश्रितान् यत्साक्षात्करणाद्भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ यत्साक्षात्करणाद्भवेन पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये नानाच्छिद्रघटोधरस्थितमहादीपप्रभाभास्वरम् नानाचित्रघटोधरस्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते ज्ञानयस्य चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात्येतत् समस्तं जगत् जानाति तमेव भान्तमनुभात्येतत् समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः श्रीबालान्धजडोपमास्तगमिति भ्रान्ताभृशं वादिनः श्रीबालान्धजडोपमास्त्वहमिति भ्रान्ताभृशं मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये रागुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् रागुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रकरणोपसंहरणतो यो भूत्सुषुप्तः पुमान् सन्मात्रकरणोपसंहरणतो यो भूत्सुषुप्तः पुमान् रागस्वाप्समिति
प्रबोधसमये यः प्रत्यभिज्ञायते प्रागस्वाप्तमिति प्रागस्वाप्तमिति प्रबोधसमये प्रबोधसमये यः यः प्रत्यभिज्ञायते प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये तस्मै तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नमः नमः। इदं इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि बाल्यादिष्वपि बाल्यादिष्वपि जाग्रदादिषु जाग्रदादिषु तथा तथा सर्वस्वस्थास्वपि सर्वस्वस्थारपि व्यावृत्तास्वनुवर्तमानमगमित्यन्तस्फुरन्तं सदा व्यावृत्ता व्यावृत्ता स्वनुवर्तमानमहमित्यन्तः स्वनुवर्तमानमहमित्यन्तः स्फुरन्तं स्फुरन्तं सदा सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया स्वात्मानं स्वात्मानं प्रकटीकरोति प्रकटीकरोति भजतां भजतां यो यो मुद्रया मुद्रया भद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये तस्मै तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नमः नमः। इदं इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः विश्वं विश्वं पश्यति पश्यति कार्यकारणतया कार्यकारणतया स्वस्वामि स्वस्वामि सम्बद्धः सम्बद्धः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः शिष्याचार्यतया शिष्याचार्यतया तथैव तथैव पितृपुत्राद्यात्मना पितृपुत्राध्यात्मना भेदतः भेदतः स्वप्ने जागृति वा य एष पुरुषो माया परिभ्रामितः स्वप्ने स्वप्ने जागति जाग्रति वा य एष एष पुरुषो पुरुषो माया माया परिभ्रामितः परिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये तस्मै तस्मै श्रीगुरुमूर्तये नमः श्रीगुरुमूर्तये इदं नमः। इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये भूरम्भांस्य नलो नीलोऽम्भरमगर्नाथो हिमांशुः पुमान् पूरभास्य पूरभास्य नलो नलोर्भरभवर्नाथो नीलोऽम्बरनाथो हिमांशुः पुमान् हिमांशुपुमान् यद्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् इत्याभाति भाति चराचरात्मकमिदं चराचरात्मकमिदं यस्यैव यस्यैव मूर्त्यष्टकम् मूर्त्यष्टकम् नान्यत्किञ्चन विद्यते विमृशतां यस्मात् परस्माद् विभोः नान्यत् नान्यत्किञ्चन किञ्चन विद्यते विद्यते विमृशतां यस्मात् परस्माद् विभोः तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये इदं नमः। इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिन् स्थवे सर्वात्मत्वमिति सर्वोत्तमत्वमिति स्फुटीकृतमिदं स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणात् तदर्थमननाध्यानाच्च सङ्कीर्तनात् येनास्य येनास्य श्रवणादमननात् श्रवणादध्यानाच्च ध्यानाच्च सङ्कीर्तनात् सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं शादीश्वरत्वं स्वतः
सर्वात्मत्वमाविभूतिसहितं स्यादीश्वरत्वं स्यादीश्वरत्वं स्वतः स्वतः सिद्धेतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् सिद्धेतत् पुनरष्टधा पुनरष्टधा परिणतं परिणतं चैश्वर्यमव्याहतम् चैश्वर्यमव्याहतम्। श्री शंकर भगवत्पादैः विरचितम् एतत् स्तोत्रं दक्षिणामूर्ति नाम स्तोत्रम्। भगवतः ईश्वरस्य परमेश्वरस्य स्तुतिरूपेण अपि वर्तते। स्तोत्रद्वारा अद्वैत ब्रह्मतत्त्वस्य अपि प्रकटनम् आचार्येण शङ्करभगवत्पादैः क्रियते च। एतत् स्तोत्रं सर्वैः विद्यार्थिभिः वेदान्तकक्षारम्भे पठन्ति, अन्ते अपि कक्षा समाप्ति समये अपि पठन्ति। एतत् स्तोत्रं दशात्मकस्तोत्रम्। अस्मिन् स्तोत्रे केचित् ध्यानश्लोकाः अपि वर्तन्ते। यथा विष्णुसहस्रनाम स्तोत्रम् इत्यस्यापि ध्यानश्लोकः वर्तते। बहवः ध्यानश्लोकाः वर्तन्ते तत्र। क्षीरोदन्वत्प्रदेशेषु जिमनिविलसत्सैक्यते भौतिकानां मालाकृप्तासनस्तस्फटिकमणिनिभैर्मुक्तिकैर्मण्डिताङ्गः इत्यादि। ललितासहस्रनाम स्तोत्रस्य आरम्भे अपि ध्यानश्लोकः वर्तते। सिन्दूरारुण विग्रहां प्रणयनामानिक्यमौलिस्फुरत् तारानायक शेखरां मितमुखी मापीन वक्षोरुहाम् इत्यादि। तद्वदेव अत्रापि ध्यानश्लोकाः वर्तन्ते। ध्यानश्लोकद्वारा ईश्वरस्य सगुण ब्रह्म रूपं वर्णयित्वा रूपं प्रति भगवतः रूपं प्रति सगुण ब्रह्म प्रति अस्माकं मनः सम्यक् तत्र स्थापितं भवति इति कृत्वा एतानि स्तोत्राणि ध्यानश्लोकाः एते ध्यानश्लोकाः अपि वर्तन्ते। 6 ध्यानश्लोकाः वर्तन्ते। स्तोत्रपठनात् पूर्वमेव एते श्लोकाः अपि ध्यानश्लोकाः वर्तन्ते। ज्ञानपूर्वकश्लोकाः पूर्वं ध्यानश्लोकाः वर्तन्ते। ज्ञान प्रतिपादितश्लोकाः दक्षिणामूर्ति श्लोकाः। तत्पूर्वम् एते श्लोकाः वर्तन्ते। तेन भगवतः ईश्वरस्य दक्षिणामूर्तेः ध्यानं
कर्तुं शक्यते इति कृत्वा एते श्लोकाः वर्तन्ते। तेषु प्रथमश्लोकः अस्ति मौनव्याख्या प्रकटित परब्रह्मतत्त्वं युवानम् इति एषः श्लोकः वर्तते। एषः श्लोकः वार्तिकायां वर्तते। अस्माभिः दृष्टं गतवर्गे दक्षिणामूर्तिस्तोत्रस्य उपरि एका वार्तिका अपि रचिता श्री सुरेश्वराचार्यैः। मानसोल्लास इति एका वार्तिका अपि रचिता। तत्त्वसुधा अपि इति अन्या व्याख्या अपि अस्ति। वार्तिकायाम् एषः श्लोकः वर्तते मौनव्याख्या प्रकटित परब्रह्मतत्त्वयुवानम्। दक्षिणामूर्ति इति अस्य पदस्य कोऽर्थः इति अस्माभिः दृष्टं। दक्षिणश्च असौ अमूर्तिश्च दक्षिणामूर्तिः इति। दक्षिणः इत्युक्ते दक्षः। दक्षः इत्युक्ते समर्थः इत्यर्थः। समर्थः निपुणः इत्यर्थः। दक्षः। दक्षिणश्च असौ अमूर्तिश्च। अमूर्ति रूप इत्युक्ते अरूप ईश्वरस्य रूपम्। अरूप ईश्वरस्य अरूप ब्रह्मणः यदि रूपं भवति तर्हि तद्रूपं निर्गुण ब्रह्म रूपं। दक्षिणामूर्ति निर्गुण ब्रह्म ईश्वर सगुण ब्रह्म ईश्वरः। निर्गुण ब्रह्मणः यदि रूपं धरति तर्हि तस्य रूपं कथं भवति इति संप्रदाये आचार्याः चिन्तितवन्तः। चिन्तित्वा सगुण ब्रह्म रूपं एतावत् भवति इति दक्षिणामूर्ति रूपं दत्ताः। अस्माभिः गतवर्गे दृष्टं दक्षिणामूर्तेः प्रत्येकम् अङ्गस्य मुख्यत्वं किम् इति। मूर्त्यष्टकम् इति। तत्त्वानि तत्र सन्ति। पंचभूताः सूर्यः चन्द्रः तथा जीवः। त्वं जीवः आत्मा इति अष्ट तत्त्वानि तत्र दक्षिणामूर्ति रूपे सन्ति, वर्णिताः सन्ति। तत्र दक्षिणः जगत् सृष्टि स्थिति संहार विषये समर्थः इत्यर्थः। दक्षिणः इति पदस्य असौ अमूर्तिः अशरीरः न तो शरीरवान्। अमूर्तिः शरीरं नास्ति। यद्यपि शरीरं नास्ति तथापि ध्यानार्थं शरीरवत् इव अस्ति अशरीरः। सः एव दक्षिणामूर्तिः। दक्षिणामूर्तिं ध्यानं कृत्वा एव स्तोत्र पठनारम्भं भवति। इदानीम् अस्य श्लोकस्य ध्यानश्लोकस्य कोऽर्थः इति दृष्ट्वा अनन्तरं दक्षिणामूर्ति स्तोत्र अध्ययनं कुर्मः। अयं श्लोकः ध्यानश्लोकः अत्यन्तं महत्त्वपूर्ण श्लोकः अस्ति। अस्मिन् श्लोके भगवतः दक्षिणामूर्तेः स्वरूपं वर्णितम् अस्ति। गतवर्गे अस्माभिः अपि दृष्टमेव।
तत्र उच्यते ईडे अन्तिमवाक्ये अन्तिमपदम् अस्ति ईडे ईडे इति क्रियापदम् ईड् ईडे नमामि इत्यर्थः अहं नमामि अहं बुद्धौ ईश्वररूपं चिन्तयामि आवाहयामि आवाहनं कृत्वा ध्यायामि यथा पूजायाम् इष्ट देवता आह्वानं कृत्वा आवाहनं कृत्वा अनन्तरं ध्यानं तदनन्तरं पूजारम्भं कुर्मः तथा अत्रापि अहं नमामि अहं नमस्करोमि नमस्कारः केन कथं क्रियते इत्युक्ते भक्तैः भक्तैः भक्तिभावेन ईश्वरं प्रति नमस्कारः क्रियते अतः ईडे इति युक्ते तत्र भक्तिभावना अपि अस्ति भक्तिभावनया अहम् ईडे अहं नमस्करोमि अहं किं नमस्करोमि कं नमस्करोमि अहं दक्षिणामूर्तिम् ईडे अहं दक्षिणामूर्तिं नमस्करोमि ईडे कीदृश सः दक्षिणामूर्तिः इत्युक्ते मौनव्याख्या पर प्रकटित परब्रह्मतत्त्वम् ब्रह्मनिष्ठैः वशिष्ठ अन्ते वसत् ऋषिगणैः आवृतम् युवानम् आचार्येन्द्रम् करकलितचिन्मुद्रम् आनन्दरूपम् आनन्दमूर्तिम् अथवा स्वात्मारामं मुदितवदनं तं दक्षिणामूर्तिम् अहम् ईडे नमस्करोमि अहम् इति कर्ता कर्तृपदम् अहम् ईडे अहं नमस्करोमि कं नमस्करोमि दक्षिणामूर्तिम् इति कर्म तस्य द्वितीया अतः एव सर्वे शब्दाः द्वितीया विभक्तौ सन्ति विशेषणरूपेण कीदृश दक्षिणामूर्तिः मौनव्याख्या परब्रह्मं प्रकटीकरोति सः आवृतं भवति सः आवृतः भवति कैः ब्रह्मनिष्ठैः वर्षिष्ठान्ते वसद् ऋषिगणैः सः युवा एव सः आचार्याणाम् इन्द्रः आचार्येन्द्रः तेन एक मुद्रा अपि प्रकटिता अस्ति करकलितचिन्मुद्रा तस्य स्वरूपम् आनन्दः आनन्दरूपः सः स्वात्मारामं स्वात्मनि आरमते स्वात्मारामं सः स्वात्मारामः मुदित वदनः सः इति विशेषणरूपेण इति वर्णनं भवति अत्र भगवान् दक्षिणामूर्तिः मौनेन शब्दं विना मौनव्याख्या मौनेन शब्दं विना शब्दान् न प्रयुज्य शब्दं विना मौनेन एव प्रकटीकरोति किं प्रकटीकरोति ब्रह्मस्वरूपं प्रकटीकरोति ब्रह्मतत्त्वं परब्रह्मणः स्वरूपं प्रकटयति शब्दम् अप्रयुज्य शब्दं न प्रयुक्तवान् किन्तु मौनेन एव परब्रह्मणः स्वरूपं प्रकटयति मौनव्याख्या प्रकटितं परब्रह्मतत्त्वं परब्रह्मणः तत्त्वं परब्रह्मतत्त्वस्य प्रकटनं
प्रकटनं करोति, प्रकटयति, परब्रह्म तत्त्वं स्वरूपं प्रकटयति। सामान्यतः लोके अस्माभिः दृश्यते। कथं ज्ञानं दीयते? पाठशालायाम् अध्यापकैः अथवा अध्यापिकाभिः कथं ज्ञानं दीयते विद्यार्थिनः प्रति? शब्दैः एव, शब्दैः एव ज्ञानं दीयते। शब्दविना कथं ज्ञानदानं भवति? न भवति किल। किन्तु अत्र शब्दान् विना एव, मौनेन एव ज्ञानं ददाति शिष्यान् प्रति। कस्य ज्ञानं? ब्रह्मज्ञानं। कथं ज्ञानं दातुं शक्यते? अत्र विषयः अस्ति ब्रह्म, परब्रह्म। परब्रह्म शब्दैः विषयीकर्तुं न शक्यते। यथा उपनिषदि अपि उक्तम् अस्ति, यतो वाचो निवर्तन्ते यस्मात् शब्दाः निवर्तन्ते इति श्रुतेः प्रसिद्धं वाक्यम् अस्ति। अतः यत् ब्रह्म प्रत्यक्षादि प्रमाणैः अगोचरं भवति, तस्य शब्दैः कथं वक्तुं शक्यते? न शक्यते किल। अतः एव मौनमेव व्याख्या भवति तस्य। अतः भगवान् दक्षिणामूर्तिः मौनं तदेव श्रेष्ठं इति मत्वा मौनव्याख्येन मौनमेव तस्य व्याख्यानं। तेन शिष्याणां प्रति ब्रह्मतत्त्वम् उपदिष्टवान्। मौनव्याख्या प्रकटित इति। मौनभाषेण प्रकटितं परब्रह्मतत्त्वं येन सः मौनव्याख्या प्रकटित परब्रह्म तत्त्वः तं मौनव्याख्या प्रकटित परब्रह्म तत्त्वम्। मौनव्याख्या प्रकटित परब्रह्म तत्त्वम् इति द्वितीया विभक्ति, तत् कर्म भवति। अहं तं नमस्करोमि ईडे। एतत् मौनव्याख्या प्रकटित परब्रह्म तत्त्वः इति समासः, बहुव्रीहि समासः। तत्र बहूनि पदानि सन्ति। मौन इत्युक्ते यत्र वाक् निवर्तते तत् मौनं, यत्र वाचः न प्रयुज्यते तत् मौनं। मुनेः भावः मौनम् अपि वक्तुं शक्यते। व्याख्या इति युक्ते किं? व्याख्या इत्युक्ते भाषणम्। आचष्टे पूर्वक क्या इति धातुः नास्ति, चक्षिङ् एव धातुः। तस्य स्थाने क्या आदेशः भवति। तेन व्याख्या इति स्त्रीलिङ्गरूपं। व्याख्या विशेषण आचष्टे इति व्याख्या इत्युक्ते विवरणम्, इंटरप्रिटेशन, एक्सप्लेनेशन इत्यर्थः। व्याख्या मौनव्याख्या, मौनेन एव व्याख्या भवति। तेन तत्त्वं प्रकटितम् अस्ति। प्रकटितम् इत्युक्ते यत् पूर्वं न प्रकटितम्, अप्रकटितं भवति, तत् प्रकटितं भवति। इदानीं प्रकटितं भवति, प्रकाशितं भवति, प्रकाशितं कृतं भवति। यत् पूर्वं गूढम् आसीत्, गूढम् अनुप्रविश्य गूढं गुह्यम् इति उपनिषदि भगवद्गीतायामपि उक्तमस्ति। गूढं गुह्यं तत्
मौनव्याख्याने इदानीं प्रकाशितं भवति। किं तत्? परब्रह्मतत्त्वम्। परं च तद्ब्रह्म, परब्रह्म, तस्य भावः तत्त्वं, परब्रह्मतत्त्वं तदिति सर्वनाम पदं। सर्वस्य नाम सर्वनाम। ईश्वरः एव जगद्रूपेण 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 आविर्भूतः अस्ति। अतः सर्वनाम सर्वेषां नाम ईश्वरनाम। अतः तत् इति सर्वनामः, सर्वनाम नाम्न नाम्नः सर्वनामपदं त्वम् इति प्रत्ययेन तत् त्वम् इत्युक्ते यस्य यत् रूपं स्वरूपम् अस्ति तत् तस्य तत्त्वम् इत्यर्थः। तत्त्वम्। अतः भगवतः व्याख्या एतावत् अस्ति। मौनरूपेण, मौनरूपिण्या व्याख्यया परब्रह्मणः प्रकटनम्। परब्रह्मणः तत्त्वं यथार्थस्वरूपं, ब्रह्मस्वरूपं यथार्थस्वरूपं प्रकटितं भवति। येन येन सह दक्षिणामूर्तिः तम् अहम् ईडे नमामि। मौनरूपेण व्याख्यानं करोति परब्रह्मणः तत्त्वं, तमहम् ईडे, नमस्करोमि। तत्रैव अन्यत् पदम् अस्ति, युवानं वसिष्ठाः वसिष्ठान्ते। युवानम् अत्र चित्रे द्रष्टुं शक्यते। तत्र गुरुः अस्ति दक्षिणामूर्तिः, सः युवा अस्ति। सः युवा, युवन् शब्दस्य प्रथम युवा, युवानो, युवानः। सः युवा इत्युक्ते तरुणः। किन्तु शिष्याः, चत्वारः शिष्याः सन्ति। सनकः, सनन्दनः, सनत्सजातीयः, सनत्कुमारः, सनत्सजातीयः इति चत्वारः ब्रह्मपुत्राः सन्ति। ते एव शिष्याः। ते अधः उपविशन्ति। ते शिष्याः ऋषयः वृद्धाः, वयोवृद्धाः अपि ज्ञानवृद्धाः अपि। ते वयोवृद्धाः ज्ञानवृद्धाः अपि। ज्ञानवृद्धाः इत्युक्ते ज्ञान संपादने योग्याः ज्ञानवृद्धाः, ते वृद्धाः। गुरुः तु युवा। इत्युक्ते गुरुः सदा युवा भवति। कथं गुरुः युवा भवति? गुरु इत्युक्ते गुरुतत्त्वस्य शाश्वतत्वं सूचयति। गुरुः सदा युवा इत्युक्ते लोके एतावत् न दृश्यते। गुरुः सदा युवा न भवति, परन्तु गुरुतत्त्वस्य शाश्वतम् एव सूचयति। अतः एव गुरुः युवा। गुरुः तरुणवत्, सदा तरुणवत् दृश्यते। तेन शाश्वतत्वं, गुरुतत्वं ब्रह्मतत्वं तत्तु शाश्वतं, तदेव सूचयति। युवानं, युवा पुरुषः, नित्यतरुणः। नित्यतरुणः इत्युक्ते सः कालेन अबाधितः भवति। ब्रह्मतत्त्वात् त्रिकाले अपि यत् तिष्ठति तदेव सत्, तद्ब्रह्म। गुरुः एव ब्रह्म एव गुरुरूपेण, ब्रह्म एव गुरुरूपेण शिष्यान् अनुग्रहार्थं
अवतरति। अतः कालेन अबाधितत्वात् गुरुः युवा। यथा मार्कण्डेयः तदा युवा भवति, 16 वर्षीयः एव भवति, तद्वत् कालप्रभावात् मुक्तः इत्यर्थः। गुरुः युवा, गुरुतत्त्वं युवा इति। युव यौति इति युवा, यः अथवा यस्य अथवा यः नित्यं बलवान् भवति, कालप्रभावात् मुक्तः भवति, सः एव युवा, नित्ययूनः, नित्यनूतनः, नित्यनूतनः, नित्ययुवा। अतः एव उच्यते गुरुतत्त्वम्। एतेन गुरुतत्त्वं सूचितमस्ति। अतः दक्षिणामूर्तिः गुरुः युवा, शिष्याः ज्ञानवृद्धाः इति। युवानं वर्षिष्ठान्ते वसदृशि गणैः। गुरुः युवा अस्ति, शिष्याः वृद्धाः, अतिवृद्धाः, वर्षिष्ठाः। वर्षिष्ठाः ऋषयः सन्ति। इत्युक्ते आत्मा नित्यः नित्य पुरापि नव एव। आत्मा नित्यः। यथा भगवद्गीतायाम् उक्तं, पुराणं पुरा अपि नवः एव आत्मा। पुराणः शाश्वतोऽयं पुराणं, पुरा अपि नव। तथा एव आत्मा यथा आत्मा नित्यनूतनः अस्ति, कदापि वृद्धः न भवति, तद्वदेव ज्ञानमपि नित्यः एव भवति, नित्य एव भवति, पुरा कदापि न भवति, नूतनः एव भवति। ज्ञानं वयसा न वृद्धः भवति, सदा अनुभवेन ज्येष्ठं भवति, नूतनं भवति। अतः एव युवा। तज्ज्ञानं ज्ञानस्वरूपं दक्षिणामूर्तिः, अतः युवा इति। नित्ययुवा, नित्यतरुणः। ज्ञानस्य वयः नास्ति। ज्ञानं तु ज्ञानम् एव, शरीरस्य एव वयः अस्ति। शरीरं तु अनात्मा। अनात्मा तु अनात्मनः एव वयः अस्ति। अनात्मा शरीरः एव जायते म्रियते इति। आत्मा तु अजः, नित्यः, शाश्वतः, पुराणः। अतः गुरुः नित्ययुवा, ज्येष्ठः। सः गुरुः ऋषिगणैः वसिष्ठ अन्ते वसत्। ऋषिगणैः आवृतः अस्ति। आवृतम् इत्युक्ते वेष्टितं, सराउण्डेड् बै। कैः आवृतः भवति दक्षिणामूर्तिः? वसिष्ठाः, वृद्धाः इत्यर्थः। ते अन्ते एव वसन्ति, अन्ते, समीपे। अतः एव अन्ते वासिनः। अन्तेवासिनः, अन्तेवासिन इत्युक्ते विद्यार्थी इत्यर्थः। विद्यार्थिन् नकारान्त शब्दः, तद्वदेव अन्तेवासिनपि। अन्तेवासी इति प्रथम एकवचनरूपं, लघुवचनम् अन्तेवासिनः, विद्यार्थिनः, शिष्याः इत्यर्थः। अत्र के शिष्याः? ऋषिगणाः शिष्याः। तैः आवृतः अस्ति दक्षिणामूर्तिः। तैः आवृतः। शिष्याः दक्षिणामूर्तेः परितः स्थिताः भवन्ति। ते वसिष्ठाः, वृद्धाः इत्यर्थः। वसिष्ठ इति पदं वृद्ध इति शब्दात् एव निष्पद्यते। चिन्तयामि, अस्माभिः दृष्टं संस्कृतकक्षायां
वृद्ध इति शब्दस्य इष्टन् प्रत्ययं योजयित्वा वर्षिष्ठ इति रूपं सिद्ध्यति। वर्षिष्ठ इष्ट इष्टन् प्रत्यय अतः ज्येष्ठ कनिष्ठ तद्वत् वर्षिष्ठ अतिशयेन वृद्धाः इति वर्षिष्ठाः। वर्षिष्ठाः वृद्धाः ते अन्ते अन्ते इत्युक्ते समीपे अन्ते अन्ते वसति अतः एव अन्ते वासी। गुरोः अन्ते समीपे के वसन्ति शिष्याः एव। यथा गुरुकुले अथवा वेदपाठशालायां शिष्याः गुरोः समीपे एव स्थित्वा उषित्वा वेद अध्ययनं कुर्वन्ति द्वादशकालम्। अतः एव ते अन्तेवासिनः इति कथ्यन्ते। अन्तेवासी शिष्याः इत्यर्थः। आश्रमे अपि गुरोः समीपे एव स्थित्वा वेदान्त अध्ययनं भवति। त्रिवर्षिक कार्यक्रम वेदांत कार्यक्रमे अन्तेवासिनः एव सर्वे। अत्र वसिष्ठाः अन्ते अन्ते वसति इति एकपदम्। तो अन्ते इति तत्र व्यवधानं न भवति। वर्षिष्ठान्ते वसदृशि तत्र व्यवधानं न भवति। अन्ते वसदृशि अन्ते वसत् अन्ते वसति इति शब्दन्त अन्ते वसन् अन्ते वसन्तो अन्ते वसन्तः इति अन्ते वसत् इति तत्र व्यवधानं न भवति। वर्षिष्ठान्ते वसदृशिगणैः ऋषिगणैः ऋषन्ति जानन्ति इति ऋषयः ते तेषां गणाः समूहाः ऋषिगणैः ऋषिगणाः तैः आवृतः भवति। परितः परितः ते परितः स्थिताः परितः स्थितैः वेष्टितं वेष्टितं भवति। दक्षिणामूर्ति तं दक्षिणामूर्ति परिवेष्टितम् आवृतं। वर्षिष्ठान्ते वसदृशिगणैः आवृतं परिवेष्टितं। ते शिष्याः ब्रह्मनिष्ठाः। अतः एव उक्तं केवलं न वयोवृद्धाः ज्ञानवृद्धाः अपि ब्रह्मणि एव येषां स्थितिः निष्ठा नितरां स्थितिः निश्चयेन स्थितिः अस्मिन् ब्रह्मतत्त्वे ब्रह्मनिष्ठः ब्रह्मणि एव येषां स्थितिः परमात्मनि एव स्थिरा भवति येषां बुद्धिः ते ब्रह्मनिष्ठाः तैः आवृतः परिवेष्टितः भवति दक्षिणामूर्तिः। तमहम् ईडे नमस्करोमि। ब्रह्मनिष्ठैः ब्रह्मणि निष्ठवद्भिः आवृतं दक्षिणामूर्तिम् अहम् ईडे नमस्करोमि। येषां बुद्धौ अथवा येषां बुद्धिः ब्रह्मणि एव स्थिरा भवति। बुद्धौ अन्य चिंतना नास्ति। अतः एव निष्ठा इति पदं प्रयुज्यते। निष्ठावद्भिः तैः ब्रह्मणि एव निष्ठावद्भिः तैः आवृतः अस्ति दक्षिणामूर्तिः। तेषां बुद्धिः ब्रह्मणि एव स्थिरा भवति। अतः निष्ठा इति ब्रह्मनिष्ठाः। सः दक्षिणामूर्तिः आचार्येन्द्रः। यद्यपि लोके बहवः आचार्याः सन्ति किन्तु आचार्याणाम् आचार्यः तस्य आचार्यः नास्ति। आचार्याणाम् आचार्यः कः? इन्द्रः कः? दक्षिणामूर्तिः एव। अतः एव सः आदिगुरुः इति। सदाशिवसमारम्भां शङ्कराचार्य मध्यमा सम्प्रदायः कस्मात् आरभ्यते? सदाशिवारम्भात् आरम्भात्
सः एव आदिगुरुः सदाशिवः दक्षिणामूर्तिः। अतः सः एव इन्द्रः, आचार्याणाम् इन्द्रः श्रेष्ठः इत्यर्थः। सः एव जगद्गुरुः आचार्यः दक्षिणामूर्तिः आचार्याणाम् इन्द्रः। कः आचार्यः? आचिनोति च शास्त्रार्थान् आचार्ये स्थापयत्यपि स्वयम् आचरति अन्यान् आचरयति। सः एव आचार्यः। आचिनोति च शास्त्रार्थान् आचार्ये स्थापयत्यपि स्वयम् आचरते, यस्मात् आचार्यः इति प्रचक्षते। सः एव आचार्यः। सः शास्त्रार्थान् आचिनोति, आचार्ये स्थापयित्वा शास्त्रार्थान् शिष्यान् प्रति आचिनोति। सः एव आचार्यः। अतः अत्र आचार्याणाम् इन्द्रः राजा दक्षिणामूर्तिः, अतः सः एव आचार्येन्द्रः। सः एव आचार्यः आचार्येन्द्रः, तम् अहं नमस्करोमि। इन्द्रः सर्वेषां श्रेष्ठः इत्यर्थः। इन्द्रः आचार्यश्रेष्ठः। आचार्यश्रेष्ठः, तस्य आचार्यः न विद्यते। सः दक्षिणामूर्तिः आचार्यः आचार्येन्द्रः, तस्य कः आचार्यः? सः आचार्यः, सः भगवान् श्रेष्ठः। अत्र एव इन्द्र इति पदं प्रयुज्यते। आचार्येन्द्रम्, आचार्याणां श्रेष्ठः, तस्य आचार्यः न। यथा अनीश्वरः इति पदमस्ति, नामावल्याम् एतत् पदं श्रूयते, अनीश्वराय नमः। अनीश्वरः इत्युक्ते किं? यस्य ईश्वरः नास्ति इत्युक्ते सः एव नाथः, अनाथः, तस्य नाथः न सम्भवति। आदिनाथः, आदि ईश्वरः, अधीश्वरः, आदिगुरुः इति तद्वत् अत्र आचार्येन्द्रः। अथवा वक्तुं शक्यते, यद्यपि ब्रह्मतत्त्वं शब्दैः प्रकटीकरणं कठिनं भवति, तथापि प्रकटीकरोति मौनव्याख्येन, चिन्मुद्रया। अतः आचार्येन्द्रः इत्यपि वक्तुं शक्यते। ब्रह्मतत्त्वम् अन्यप्रमाण अगोचरत्वात् शास्त्रप्रमाणैः एव वक्तुं शक्यते। तत्रापि केवलं मुद्रया एव ब्रह्मतत्त्वं प्रकटीकरोति, अतः आचार्येन्द्रः इति अपि वक्तुं शक्यते। आचार्येन्द्रः इति तस्य हस्ते द्रष्टुं शक्यते एका मुद्रा, चिन्मुद्रा, चित्तमुद्रा, चिन्मुद्रा। चिन्मुद्रा इत्युक्ते ज्ञानमुद्रा। चिन्मुद्रा ज्ञानमुद्रा एव। तेन तया किं प्रकटयति? जीवात्म परमात्मनोः एकतां प्रकटयति, दर्शयति चिन्मुद्रया। चिन्मुद्रया परमार्थ जीवब्रह्म ऐक्यं, तदेव तत्त्वम् एकत्वं दर्शयति। अंगुष्ठः परमात्मा भवति, तर्जनी जीवात्मा। अंगुष्ठः परमात्मा, तर्जनी जीवात्मा। तयोः अंगुष्ठः यदा तर्जन्या सह मेलनं भवति, इत्युक्ते अंगुष्ठः परमात्मा, तर्जनी जीवात्मा, अतः जीवब्रह्मणोः मिलित्वा एकत्वं, तदेव सूचयतः चिन्मुद्रया। अंगुष्ठः तर्जनी च मिलित्वा इत्युक्ते जीवब्रह्मणोः मेलनम् एकत्वं, तदेव चिन्मुद्रया सूचितः अस्ति।
अस्याः मुद्रायाः अर्थः यः जीवात्मा तर्जनी जीवात्मा भवति, सः जीवात्मा अहङ्कारं त्यक्त्वा अन्य यथा अहङ्कारं त्यक्त्वा तत्र अस्ति कनिष्ठिका अनामिका मध्यमा अङ्गुल्याः अपि सन्ति, ते त्रिगुणाः। मध्यमा अनामिका कनिष्ठा इति अङ्गुल्याः सन्ति किल, ते त्रिगुणाः। अतः त्रिगुणेभ्यः पृथक् कृत्वा अंगुष्ठेन इत्युक्ते परमात्मना यदा जीवात्मा इत्युक्ते तर्जनी जीवात्मा परमात्मना सह जीवात्मा तर्जनी अंगुष्ठेन सह यदा मिलति तदा द्रष्टुं शक्यते एका पूर्णता, ए सर्कल, तदेव पूर्णता भवति। पूर्णमिति तत्त्वम् अस्ते प्रकटयति। पूर्णत्वं जीव ब्रह्मणोः ऐक्यं पूर्णत्वं। जीवः यदा जीवः जानाति अहं ब्रह्मणः न भिन्नः इति, तदा एव तस्य पूर्णत्वं सम्भवति। पूर्णत्वम् इत्युक्ते तत्तु स्वरूपः, न तु अर्थैः अथवा कामैः अथवा धर्मैः पूर्णत्वं न सम्भवति। ज्ञानेन एव पूर्णत्वं सिद्धविषयत्वात्। अतः जीवात्मा परमात्मना सह यदा मिलति, तर्जनी अंगुष्ठेन मिलित्वा तत्र एकं पूर्णत्वं दृश्यते, सर्कल दृश्यते किल, तदेव पूर्णं भवति। त्रिगुणेभ्यः पृथक् कृत्वा जीवात्मा यदा परमात्मना सह मिलति, ज्ञानेन मेलनम् इत्युक्ते ज्ञानद्वारा मेलनं, तदा एव पूर्णता सम्भवति। तदेव चिन्मुद्रया भगवान् दर्शयति तत्तत्त्वं ब्रह्मतत्त्वं। करकलित चिन्मुद्रम्, करकलित करे अस्ते कलिता इत्युक्ते धृता, करे कलिता चिन्मुद्रा येन सह करकलित चिन्मुद्रः तं दक्षिणामूर्तिम् अस्ते चिन्मुद्रां धारयन्तं दक्षिणामूर्तिम् अहं नमामि। चिन्मुद्रा इति अस्मिन् पदे चित् मुद्रा, चित् इत्युक्ते चैतन्यं, मुद्रं ददाति इति मुद्रा। या मुदम् अथवा या मुदम् इत्युक्ते आनन्दं। मुदाकरागमोदकम् अस्ति किल, मुदा आनन्दं। या आनन्दं, यत् आनन्दम् अथवा या आनन्दं ददाति सा मुद्रा, या मुदं ददाति सा मुद्रा, चिन्मुद्रा। अतः चिन्मुद्रया ब्रह्मतत्त्वं जीव ब्रह्म ऐक्यं प्रकटीकरोति। अनन्तरम् अस्ति चिन्मुद्रमानन्द आनन्दरूपं। तस्य रूपम् आनन्दरूपम्, आनन्दः एव स्वरूपं तस्य, आनन्दम् एव तस्य स्वरूपम्, आनन्दरूपम्। आत्मा तु सच्चित् अनन्तः,
अनन्तत्वात् आनन्दः, अतः एव आनन्दः पूर्णः इति अर्थः। आनंद रूपम्, आनंद स्वरूपम्, आनंद मूर्तिम्, आनंदमूर्तिः सः एव दक्षिणामूर्तिः। आनन्दस्य स्वरूपं, साक्षात् आनन्दस्य स्वरूपं, पूर्णस्वरूपः इति अर्थः। पूर्णस्वरूपः, तस्य स्वरूपं पूर्णः। यद्यपि शरीरवत् दृश्यते तथापि शरीरैः न परिच्छिन्नः भवति, पूर्णः। सः ईश्वरः पूर्णः, सः एव अहमपि। तदेव चिन्मुद्रया, तदेव चिन्मुद्रया उपदिष्टः अस्ति भगवता। सः स्वात्मा रामः मुदितवदनः। ईश्वरः स्वात्मा रामः, स्वात्मनि आरामः। यः आत्मनि एव रमते सः स्वात्मा रामः। यः आत्मनि ब्रह्मात्मनि एव रमते, ब्रह्मात्मनि एव तस्य रमणं, न तु भाग्यविषयेषु, न तु इन्द्रियविषयेषु। तस्य रमणं स्वात्मनि एव, स्वस्य आत्मनि एव। अतः एव स्वात्मा रामः। तं स्वात्मा रामम् अहं दक्षिणामूर्तिं, स्वात्मा रामं दक्षिणामूर्तिम् ईडे नमस्करोमि। मुदितवदनं, मुदितवदनः, तं मुदितवदनं। मुदित प्रसन्न, प्रसन्नम् इत्यर्थः मुदित। मुदितवदनं प्रसन्नमुखम्। मुद् धातोः तप्रत्ययं योजयित्वा मुदित, मुदितवदनः इति बहुव्रीहि समासः। मुदितः, मुदितं वदनं यस्य सः। बहुव्रीहि समासे द्रष्टुं शक्यते। यदि प्रथमपदं निष्ठा प्रत्ययान्तं भवति तर्हि बहुव्रीहि एव। अत्र मुदितः, मुदितं, मुदितं वदनं, मुदितमुद्धातोः तप्रत्ययं योजयित्वा मुदित इति प्रातिपदिकं सिद्ध्यति। मुदित, मुदितं प्रसन्नम् इत्यर्थः। वदनम् इत्युक्ते मुखं। मुदितवदनं सदा प्रसन्नं मुखः। तस्य प्रसन्नत्वं न तु बाह्यपदार्थेभ्यः आगच्छति प्रसन्नता, किन्तु अंतरात्मनः आनंद स्वात्मारामः सः, अतः मुदितवदनः सदा। अन्यत्रापि अन्य अर्थः अपि, अन्यः अर्थः अपि वक्तुं शक्यते मुदितवदनः इति। तं दक्षिणामूर्तिं दृष्ट्वा शिष्याणां दुःखानि नश्यन्ति, अतः मुदितवदनः। गुरुं दृष्ट्वा, गुरुं दृष्ट्वा एव, दृष्ट्वा शिष्यवर्गाणां दुःखं नश्यति, दुःखानि नश्यन्ति, अतः मुदितवदनः इत्यपि वक्तुं शक्यते। दर्शनमात्रेण, कटाक्षेण, गुरोः कटाक्षेण एव शिष्यवर्गाणां दुःखनाशः भवति, अतः मुदितवदनः इत्यपि वक्तुं शक्यते। मुदितवदनः दक्षिणामूर्तिः, तं दक्षिणामूर्तिम् आनन्दमूर्तिम्, आनन्दस्वरूपं, साक्षात् आनन्दस्य स्वरूपं, स्वरूपः दक्षिणामूर्तिः। अहं दक्षिणामूर्तिम् ईडे नमस्करोमि, स्तुतिं करोमि। स्तौमि इत्यर्थः। स्तौमि, स्तुति नमस्काररूपेण, स्तुतिः नमस्कारं कृत्वा एव, कृत्वा स्तुतिं करोमि अहम्। तादृशम्, एतादृशं दक्षिणामूर्तिम् अहम् ईडे स्तौमि। स्तौमि, ईडे इति, ईडे इति, ईड् इति युक्ते स्तुति। ईडे सुतो अर्थे प्रयुज्यते ईड् धातुः। यदा भक्तिभावेन स्तुतिं करोति भक्तः, तर्हि किं करोति भक्तः? नमस्कारमेव करोति।
ईडे नमस्करोमि, ईडे स्तुत्वा नमस्करोमि स्तुति, किन्तु ईड् धातोः अर्थः स्तुतिः इति। अहं स्तौमि, स्तौमि इति अर्थः, स्तुतिं करोमि, ईश्वर स्तुतिं करोमि, भक्ति भावेन ईश्वर स्तुतिं करोमि, नमस्करोमि, ईडे इति, पूजां करोमि। अतः मौन व्याख्या प्रकटित परब्रह्म तत्त्वं यः भगवान् मौनम् एव उपयुक्तवान्, तेन परब्रह्मणः तत्त्वं गुह्यतत्त्वं प्रकटीकरोति। सः युवा एव, सः वर्षिष्ठैः अन्ते वसत् ऋषिगणैः आवृतः भवति। यद्यपि सः दक्षिणामूर्तिः गुरुः नित्ययुवा अस्ति, तथापि सः शिष्यैः शिष्यवर्गैः ऋषिभिः आवृतः अस्ति। तस्य हस्ते एका मुद्रा दृश्यते, तस्य अर्थः जीवात्मा परमात्मनोः तया मुद्रया जीवात्मा परमात्मनोः एकतां बोधयति। सः आनन्दमूर्तिः, स्वात्मारामः, आनन्दस्वरूपः। सः सदा सन्तुष्टः भवति, तत् द्रष्टुं शक्यते तस्मिन् मुखे मुदितवदनः सदा। एतादृशं दक्षिणामूर्तिम् अहम् ईडे, अहं स्तौमि, नमस्करोमि इत्यर्थः। इति अस्य श्लोकस्य अर्थः। ध्यानश्लोकः। एतावत् ध्यानं कृत्वा स्तोत्ररटनं कुर्वन्ति विद्यार्थिनः। स्तोत्ररटनं तत्तु स्तोत्रं यदि स्तोत्राणि कण्ठस्थः भवन्ति तर्हि स्तोत्रचिन्तनमेव मननरूपेण भवति। ध्यानश्लोकैः ईश्वर ध्यानं कृत्वा अनन्तरं बुद्धिः ब्रह्मतत्त्वे लीयते। दक्षिणामूर्ति स्तोत्रेषु ब्रह्मतत्त्वमेव उक्तम् अस्ति। अतः ध्यानम् आरम्भे ईश्वरस्य सगुण ब्रह्मं ज्ञात्वा अन्ते सः सगुण ब्रह्म ईश्वरः निर्गुणम् इति ज्ञातुं शक्यते। अतः ध्यानश्लोकाः वर्तन्ते। आरम्भे 6 ध्यानश्लोकाः, तान् पठित्वा अनन्तरं स्तोत्रप्रवेशं कुर्मः। इदानीम् अद्य कक्षाम् अत्र समापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः। ధన్యవాదాలు జీ. ధన్యవాదాలు. सर्वेषां युगादि शुभाशयाः। ధన్యవాదాలు జీ. ధన్యవాదాలు శరణ్ జీ. धन्यवादः। ధన్యవాదాలు జీ. धन्यवादः।